नमः शिवाय नमः शंभवाय च नमो भवाय च नमः शंकराय च शिवाय च शिवतराय च ईशान सर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्मादिपतिर्ब्रह्मणं शिवो मे अस्तु सदा शिवं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अघोरेभ्यः घोरेभ्यः घोरे घोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते रुद्ररूपेभ्यः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमः बलाय नमः बलप्रमथनाय नमः सर्वभूतदमनाय नमः मनमनाय नमः सद्योजातं प्रपद्यामि सद्योजाताय नमो नमः भवे भवे नाति भवे भवस्वमां भवद्भवाय नमः नमः साय नमः प्रातः नमः रात्र्याय नमः दिवाय नमः भवाय च रुद्राय च उभाभ्यां मकरं नमः यस्य निश्वसितं वेदाय वेदेभ्योऽखिलं जगत् निर्ममेतमहं वन्दे विद्यातीतमैश्वरं त्र्यम्बकमजामहि सुगन्धिं विष्णुवर्धनं उर्वारुकमन्दनं मृत्युर्मुक्षीमां तस्मै रुद्राय नमस्तु नमः पार्वतीपतये शिव हर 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 महादेव महामृत्युंजय।